दुर्गा <Durga> आपदुद्धारकस्तोत्रम् नमस्ते शरण्ये शिवेतानुकम्पे नमस्ते जगद्वापिके विश्वरूपे नमस्ते जगद्वन्द्यपादारविन्दे नमस्ते जगद्दारिवित्राहि दुर्गे नमस्ते जगच्चिन्त्यमानस्वरूपे नमस्ते महायोगिनिरूपे नमस्ते नमस्ते सदानन्दरूपे नमस्ते जगद्धारिणि त्रहि दुर्गे अनाथश्च दीनस्य तृष्णाधुरस्य भयार्दस्य भीतस्य भद्रस्य जन्तोः त्वमेकागतिर्देविनिस्तारकर्त्री नमस्ते जगद्दारिणि त्राहि दुर्गे अरण्ये रणे दारुणे शत्रुमध्ये अनले सागरे प्रान्तरे राजेः त्वमेकागरिर्देविनिस्तारनौ गा नमस्ते जगद्दारिणि त्राहि दुर्गे अपारे महादुस्तरे अत्यन्तघोरे विपत्सागरे मज्जताम् देहभाजा त्वमेकागतिर्देवि निस्तारहेतु नमस्ते जगत्तारिडित्राहि दुर्गे नमश्चण्डिके चण्ड समुत्खण्डिता खण्डिता शेषशत्र त्वमेका गतिर्दे विनिस्तारबीजम् नमस्ते जगत्तारिनित्रा हि दुर्गे त्वमेवघभावा धृता सच्चवादी न जाता जिता क्रोधना क्रोधनिष्ठा ीडापिङ्गला त्वं सुषुम्ना च नाडी नमस्ते जगत्तारिणित्राहि दुर्गे नमो देवि दुर्गे शिवेभिमदादे सरस्वच्चरुन्धश्च भोगस्वरूपे विभूतिः शचीकालरात्रिः सती

स सर्वम् दुष्कृतम् प्राप्नोति परमम् पदम् पठनादस्य देवेशि किम् न सिध्यति भूतले स्तवराजमिदम् देवि सङ्क्षेपाद्गरितम् मया